श्रीलक्ष्मीनरसिंहमन्त्रराजपथस्तोत्रम् श्रीपार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्यानां गुह्यमेव च ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभम्। श्री ईश्वर उवाच उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। वृत्तोत्फुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुम् उग्रं नमाम्यहम्। सर्वैरवद्यतां प्राप्तं सबलौघं दितेः सुतं नखाग्रैः शकलीचक्रे यस्तं वीरं नमाम्यहम्। पदावष्टब्दपातालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहम्। ज्योतिं शर्केन्दुनक्षत्र ज्वलनादिन्यनुक्रमात् ज्वलन्ती तेजसा यस्य तं ज्वलन्तं नमाम्यहम्। सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत् सिंहवच्चैव यस्य रूपं महात्मनः महाशटं महादंष्ट्रं तं नृसिंहं नमाम्यहम्। यन्नामस्मरणाद्भीताः भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम्। सर्वोऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टः यस्तं भद्रं नमाम्यहम्। साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यहम्। नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नुते तं नमाम्यहम्। दासभूताः स्वतः सर्वे ह्यात्मानं परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम्। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वनिर्णयं त्रिसन्ध्यं यः पठेत् तस्य श्रीर्विद्यायुश्च वर्धते।